ॐ देवी सुरेश्वरि भगवति गङ्गे त्रिभुवनतारिणि तरलतरङ्गे शङ्करमालि विहारिणि विमले मम मतिरास्तां तव पदकमले भगीरथि सुखदायिनि मातस्तव जलमहिमा निगमे ख्यातः नाहं जाने तव महिमानं पाहि कृपामहिमामज्ञानम् हरिपदपाद्यतरङ्गिनि गङ्गे हिमविधुमुक्ता धवलतरङ्गे दूरीकुरु मम दुष्कृतभारं कुरु कृपया भवसागरपारम् तव जलममलाङ्गेन निपीतं परमपदं खलु तेन गृहीतं मातर्गङ्गे त्वय्यो भक्तः किल तं द्रष्टुं नयमशक्तः पतितोद्धारिणि जाह्नवी गङ्गे खाण्डितगिरिवरमण्डितभङ्गे भीष्मजननि हे मुनिवरकन्ये पतितनिवारिणि त्रिभुवनधन्ये कल्पलतामिव फलदं लोके प्रणमति यास्त्वान्न पतति शोके पारावारविहारिणि गङ्गे विमुखयुवति कृततरलापाङ्गे तव चेन्मातस्रोतस्नातरा तव चेन्मातस्रोतस्नातः पुनरपि जातरे सोऽपि न जातः नरकणिवारिणि जाह्नवी गङ्गे कलुषविनाशिनि महिमोत्तुङ्गे पुनरसदङ्गे पुण्यतरङ्गे जय जय जाह्नवी करुणापाङ्गे इन्द्रमुकुटमनिराजितचरणे सुखदे शुभदे भ्रट्यशरण्ये रोगं शोकं तापं पापं हर मे भगवति कुमतिकलापं त्रिभुवनसारे वसुधाहारे त्वमसि गतिर्मम खलु संसारे अलकानन्दे परमानन्दे कुरु करुणामयि कातरवन्द्ये तव ठठनिकटे यस्य निवासः खलु वैकुण्ठे तस्य निवासः वरमिह नीरे कमठो मीनः किं वा तीरे शरतः क्षीणः अथवा श्वपचो मलिनो दीनः तव न हि दूरे नृपतिकुलीनः भूभुवनेश्वरि पुण्ये धन्ये देवि द्रवमयि मुनिवरकन्ये गङ्गास्तवमिममलं नित्यं पठति नरो यः स जयति सत्यम् येषां हृदये गङ्गा भक्तिः तेषां भवति सदा सुखमुक्तिः मधुरा कान्तान् पक्षाटिकाभिः परमानन्दकलितललितभिः गङ्गस्तोत्रमिदं भवसार वाञ्छितफलदं विमलं सारं शङ्करसेवकशङ्कररचितं पठति सुखी स्तव इति च समाप्तः शङ्करसेवकशङ्कररचितं पठति सुखी स्तव इति च समाप्तः जय जय गङ्गे जय हर गङ्गे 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 भोले गंगा माता की जय। ओम श्री हेमवती समेत श्री गंगाधरेश्वर स्वामिने नमः।
अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे प्रातः स्मरामि परमेश्वरवक्त्रपद्मं भावाक्षकीलपरिशोभितपाङ्क्षबाणाम् भस्मत्रिपुण्डररचितां फणिकुण्डलास्यं कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातः स्मरामि परमेश्वरबाहुदण्डान् खट्वङ्गशूलहरिण सुपिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्रलेखान् सौवर्णकङ्कणमणिद्युतिभासमानाम् प्रातः स्मरामि परमेश्वरपादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वरपुण्यमूर्तिम् कर्पूरकुन्दधवलङ्गजचर्मचेलम् गङ्गाधरं कनकबद्धविभासमानाम् कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम् संसारतापशमनं कलिकल्मषद्घ्नम् गोकोठितानफलदं स्मरणेन पुंसाम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलाग्रीवाय मङ्गलम् वृषारुद्राय भीमाय व्याघ्रचर्मम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमलभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्रागिनी नेत्राय नमर्कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम् सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् अघोराय च घोराय महादेवाय मङ्गलम्